नमो नमः। सर्वेषां सुप्रभातम्। अद्य माननीयस्य भारतदेशप्रधानमन्त्रिणः श्री नरेन्द्रमोदीमहोदयस्य एकं विशिष्टं सन्देशं शृणुमः। भोः मित्राणि, विकसितभारतस्य नवसङ्कल्पाः। विकसितभारतस्य नवसङ्कल्पाः। माननीयः प्रधानमन्त्री श्री नरेन्द्रमोदीमहोदयः कर्नाटकराज्ये माण्ड्यामण्डले विद्यमानस्य आदिचुञ्चनगिरिमठे कालभैरवमन्दिरस्य उद्घाटनावसरे स्वास्थ्यसेवायाम् आध्यात्मिकचैतन्यस्योपरि बलम् अददत्। तस्मिन्नवसरे प्रधानमन्त्री महोदयः विकसितभारतस्य नवसङ्कल्पान् अस्माकं समक्षम् उपस्थापितवान्। एते नवसङ्कल्पाः एवं सन्ति। तत्र प्रथममस्ति जलसंरक्षणम्, एवञ्च जलप्रबन्धनम्। द्वितीयमस्ति मातुः नाम्ना एकः वृक्षः इत्यभियानस्य अन्तर्गतत्वेन वृक्षारोपणम्। तृतीयमस्ति सार्वजनिकधार्मिकस्थानेषु स्वच्छतायाः अभियानम्। ततः चतुर्थः स्थानीय अथवा देशीय उत्पाद्यानां विनियोगस्य प्रोत्साहः। वोकल फॉर लोकल। देशीयपर्यटनस्य प्रोत्साहः। षष्ठः रसायनमुक्त प्राकृतिकव्यवसायस्य प्रोत्साहः। सप्तमः रागी धान्येन सह स्वस्थभोजनं तथा तैलस्य अल्पोपयोग